नमस्ते गणपतये। त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदित त्वत्तो जायते, सर्वजगदित त्वत्तस्तिष्ठति, सर्वजगदिदं त्वयि लयमेष्यति, सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदित त्वत्तो जायते, सर्वजगदित त्वत्तस्तिष्ठति, सर्वजगदिदं त्वयि लयमेष्यति, सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं। रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पेन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पेन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं। बिन्दुवृत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुवृत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत् तव मणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम्। अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत् तव मणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत् तव मणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय। त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत् तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत् तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतिपुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्द द्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्र त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तवमणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतिपुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि, त्वमेव केवलकर्तासि, त्वमेव केवलधर्तासि, त्वमेव केवलहर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः, त्वमानन्दमयस्व ब्रह्ममय, त्वं सच्चिदानन्द द्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते, सर्वजगदीत त्वत्तस्तिष्ठति, सर्वजगदीदं त्वयि लयमेष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतं, त्वं कालत्रयातीतं, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं चं वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पेन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतुवंश्मि सत्यं वंश्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमविशिष्यम् अवपश्यत्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्व चिन्मयः त्वमानन्दमयस्व ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीत त्वत्तो जायते सर्वजगदीत त्वत्तस्तिष्ठति सर्वजगदीदं त्वयि लयमेष्यति सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमाग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्तव मणुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्रान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या। गणकः ऋषिः निचृद गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं चं वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पेन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।